शेखर भारती पाहि माम्. Hi everyone, I'm Shritya. I'm Gayatri. We're going to recite Saundarya Hari Sloka, second sloka, and we're going to start with Dhyana Slokam. माला सुधा कुंभ विबोध मुद्रा विद्या विराजत करवारि जाता अपार कारुण्य सुधाम्बुराशीं श्री शारदाम्बां प्रणतोऽस्मि नित्यम्. Second sloka. तनीयां सम्पांसुं तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम्. वहत्येनं शौरिः कथमपि सहस्रेण शिरसा हरः संश्रुत्यैनं भजति वसितोद्धूलनविधिम्.